सोमयाज्ये वैव सोमयाजी सोमयाज्येव सकुंसमेव सोमयाजी सोमयाज्येव सन् सोमयाजीदिति सोमयाजी एव सकुंसमेवैव सन्नयेन्नयेत् समेवैव सन्नयेत् सन्नयेन्नयेत् सकं सन्नयेत् पयः पयो नयेत् सकं सन्नयेत् पयः नयेत् पयः पयो नयेन्नयेत् पयो वै वै पयो नयेन्नयेत् पयो वै यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः श्री गंगा पार्वती समेत व्यासेश्वराभ्यां नमो नमः। मास शिवरात्रि महापर्वणि मुक्कनुम महापर्वणि महापुण्यकाले स्थिरवासर प्रयुक्त उत्तरायण महाप्रणव पुण्यकाले प्रार्थना नमस्कारान् समर्पयामि। नमः पार्वतीपतये हर हर महादेव। शतमानं भवति शतायुः पुरुषस्यतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति। सह कुटुंबानां गंगा पार्वती समेत व्यासेश्वर अनुग्रह सिद्धि द्वारा धर्म मार्ग आचरण सिद्धिरस्तु।